यत्तधरणं धरधरणं महाविष्णवे नमः सदा विष्णवे नमः चतुर्थ्यादिने नमः श्रीहे नमः पवित्रे नमः प्रमोदाय नमः कीर्वावं पोष्टि नमः चौष्टि नमः मकीर नमः लोकमात्रे नमः पद्मनेत्रे नमः बिल्ववनस्ताय नमः विचित्रक्षोमतराजे नमः पृथक्षौणी नमः पट्टबिल्वपनोपेतं गजलिमः सुरत्नगलगन्धर्वकेजुरङ्कितगोभीताय नमः कटिकोज्ज्वलाय नमः माङ्गल्यभरणविदाहनमुदिते नमः तटतं सर्वस्वभीताय नमः आदिवल्लभाय नमः रुद्रजुश्यामधूपाय नमः ब्रह्मविष्णुरुद्रात्मिकाय नमः त्रिकालज्ञान सम्पन्ने नमः श्रीं श्रीः नमः महालक्ष्मी नमः श्रीभूमिराधनेदा प्रसन्न वेंकटेश्वर स्वामी दिव्यधरणगंगाभ्यां नमो नमः स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण मयि महिषा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वेषाम् अखिलभक्तजनानां क्षमस्थैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिवृद्धिर्भूयादिति भवन्तः मां तोळुगन्तु अस्मिन् आलये नित्यकैङ्कर्यवराणां सर्वेषां भक्तजनानां क्षेमलाभकरसिद्धिर्भूयात् भवन्तो मां तोळुगन्तु अस्मिन्नालये नित्योत्सवपक्षोत्सव मासोत्सव संवत्सरोत्सव जनोत्सवादि अनेक उत्सवान् अलङ्कृतं भूयात् भवन्तो महान्तो अनुगृह्णन्तु सर्वाभिनदी तथा कानां कूपानादि जलः समृद्धिर्भूयात् भवन्तः महान्तो अनुगृह्णन्तु सर्वे जनाः सुखिनो भवन्तु समस्तः सम्मङ्गलानि भवन्तु।